विष्ठिताय शुक्ल ध्यानाय पवित्राय सर्वज्ञाय स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोक मही व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीराय त्रिलोक वंशकराय सत्य ज्ञानाय सत्य ब्राह्मणी धनेन्द्र फणा मंडल मंडिताय ऋषि यारिका शावक शाविका प्रमुख चतुर्सर्ग उपसर्ग विनाशनाय घाती कर्म विनाशनाय अघाती कर्म विनाशनाय अबाधम अस्माकं श्रेष्ठी श्रीमान डॉक्टर अशोक जी, आशा जी, आयुष जी, आकांक्षा जी, आराध्या जी, जितेंद्र जी, रेखा जी, सौरभ जी, क्षमा जी, निर्माण जी, रश्मि जी, सालावतिया परिवार, अलवर निवासनाय, आगरा निवासनाय स परिवारस्य एवं समस्त जैन समाजस्य श्रेष्ठी श्रीमान गौरव जी, रजनी जी, मेरू जी, हिमांशु जी, यशस्वी जी, शुभम जी, रिंकी जी, मंजू जी, सविता जी, श्रेष्ठी श्रीमान चैन रूपचंद जैन बाफना जी, बेंगलोर निवासना सा परिवार से श्रेष्ठी श्रीमान अशोक जी, मीना जी, आगरा निवासना सा परिवार से श्रेष्ठी श्रीमान प्रफुल्ल जी, उषा जी, इंदौर निवासना सा परिवार से एवं समस्त संस्थानम अवयदानम संयुक्त परिवार से एवं समस्त ज्ञानदानम गुरुकुल के बच्चों के अध्ययन हेतु एवं समस्त औषधि दानम मरीज के शीघ्र स्वास्थ्य लाभ हेतु एवं आरोग्यार्थम च एवं अरिष्ट निवारणार्थम एवं समस्त बदलोरे एवं समस्त भारतीय राजनीतिक विकल्प पार्टी के समस्त कार्यकर्ता हेतु एवं समस्त प्राणियों के सद्भावना हेतु एवं समस्त देखने वाले सुनने वाले सा परिवार से व्याधिम धनंतु व्याधिम धनंतु व्याधिम धनंतु मृत्युम छिन विनोने अति कामम छिन विनोने पारसनाथ इत्यभ्यो नमः। श्री शांतिरस्तु सदास्तु शिवमस्तु नित्यमारोग्यमस्तु पुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिस्तु कुल गोत्र धन्य धान्य सदास्तु सद्धर्म बल आयु आरोग्य ऐश्वर्य वृद्धिरस्तु। ओम ह्रीं शांति निरंतर तबो भव भवितान शांति कसाय जय रुम्बित वे शांति सुहावे महिमा वित्त पुण्यवाना। इत्येन मन्त्रेण नवग्रहणं शान्त्यार्थिगन्धोदकधारावर्षिणं सम्पूज्यकानां प्रतिपालकानां यतीन तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शान्तिं भगवान् जिनेन्द्र करोतु शान्तिं भगवान्।